ओम श्री परमात्मने नमः। श्रीमद् भगवद गीता अथ चतुर्दशा अध्यायः। परम भूया प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम् यद् ज्ञात्वा मुनेः सर्वे परां सिद्धिम् इतः गतः। इदं ज्ञानमुपाश्रित्य मम साधर्म्यम् आगताः। सर्गे अपि न उपजायन्ते प्रलये सर्गे अपि न उपजायन्ते प्रलये न व्यथन्ति च प्रलये न व्यथन्ति च। मम योनि महद्ब्रह्म मम योनि महद्ब्रह्म तस्मिन् गर्भं ददामि अहम्। संभवः सर्वभूतानां तथा भवति भारत। सर्वयोनिषु कौन्तेय मूर्तया संभवन्ति यः तासां ब्रह्म महत् योनि अहं बीज प्रदा पिता। सत्वरज तमा इति गुणाः प्रकृति संभवः निबध्नन्ति महाबाहो देहे देहिनम् अव्ययम्। तत्र सत्वं निर्मलत्वात् प्रकाशकमानामयम्। सत्व सुखसंगेन बध्नाति ज्ञानसंगेन च अनघ। सुखसंगेन बध्नाति ज्ञानसंगेन च अनघ। रजा रागात्मक विद्धि तृष्णा संग समुद्भवम्। निबध्नन्ति कौन्तेय कर्म संगेन देहिनम्। तमातु अज्ञानजम विद्धि मोहनम सर्वदेहिनाम्। प्रमादालस्य निद्राभिः तत् निबध्नाति भारत। तत् निबध्नाति भारत। सत्वं संजयति सत्वं संजयति सत्वं सुखे संजयति सत्वं सुखे संजयति रजा कर्मणि भारत। रजः कर्मणि भारत। सत्वं सुखे संजयति रजा कर्मणि भारत। ज्ञानमावृत्य तु तमः प्रमादे संजयति उत। प्रमादे संजयति उत। रागः तमाच रजा तमाच अभिभूया सत्वं भवति भारत। रजा सत्वं तमाचैव तमा सत्वं रजा ततः। तमा सत्वं रजा ततः। सर्वद्वारेषु देहे अस्मिन् प्रकाशः उपजायते। ज्ञानं यदा तदा विद्यात् विवृद्धं सत्वम् इति उत। विवृद्धं सत्वम् इति उत। लोभ प्रवृत्ति आरंभः कर्मणाम् अशमः स्पृहा रजसी एतानि जायन्ते विवृद्धे भरत ऋषभः। विवृद्धे भरत ऋषभः।
अप्रकाशा अप्रवृत्तीच अप्रकाशा अप्रवृत्तीच प्रमाद मोह एव च तमसी येतानि जायन्ते विवृद्धे कुरुनंदन विवृद्धे कुरुनंदन यदा सत्वे प्रवृत्ते तु प्रलयं यान्ति देहभृतः यदा प्रवृत्ते यदा सत्वे प्रवृद्धे तु प्रलयं याति देहभृतः तदा उत्तम विधान लोकान अमलान प्रतिपद्यते रजसी प्रलयं गत्वा कर्मसंगीषु जायते रजसी प्रलयं गत्वा कर्मसंगीषु जायते तथा प्रेरणाः तमसि मूढ़योनिषु जायते तथा प्रलीनाः तमसि मूढ़योनिषु जायते कर्मणा सुकृतस्याहु सात्विकं निर्मलं फलम् सात्विकं निर्मलं फलम् रजसा तो फलम दुःखम अज्ञानम तमसा फलम रजसा तो फलम दुःखम अज्ञानम तमसा फलम अज्ञानः तमसा फलम सत्वात् संजायते ज्ञानम रजसा लोभ एव च सत्वात् संजायते ज्ञानम रजसा लोभ एव च प्रमाद मोह तमसा भवता अज्ञानम एव च प्रमाद मोह तमसा भवता अज्ञानम एव च ऊर्ध्वं गच्छन्ति सत्त्वस्थः मध्ये तिष्ठन्ति राजसः जघन्य गुणवृत्तिष्ठः अधः गच्छन्ति तामसः अधः गच्छन्ति तामसः न अन्यं गुणेभ्यः कर्तारं यदा द्रष्टा अनुपश्यति गुणेभ्यश्च परम व्यक्ति मद्भावं सः अधिगच्छति मद्भावं सः अधिगच्छति गुणान् एतान् अतीत्य त्रीन् देहि देह समुद्भवः देहि देह समुद्भवः जन्म मृत्यु जरा दुःखैः विमुक्तः अमृतम् अश्नुते जन्म मृत्यु जरा दुःखैः विमुक्तः अमृतम् अश्नुते कैः लिंगैः त्रीन् गुणान् एतान् अतीता भवति प्रभोः किमाचारः कथं च एतान् त्रीन् गुणान् अतिवर्तते प्रकाशं च प्रवृत्तिं च मोहम् एव च पाण्डव प्रकाशं च प्रवृत्तिं च मोहम् एव च पाण्डव न दृष्टि संप्रवृत्तानि न निवृत्तानि कांक्षति उदासीनवताशिनः गुणैः यः न विचाल्यते
गुणा वर्तन्ते इति एव यः अवतिष्ठति न इंगते, यः अवतिष्ठति न इंगते। सम दुख सुखा स्वस्था समलोष्टा स्म कांचना, सम दुख सुखा स्वस्था समलोष्टा स्म कांचना, तुल्य प्रिया प्रिया धीरा तुल्य निंदात्म संस्तुति, धीरा तुल्य निंदात्म संस्तुति। मानापमानयोः तुल्य तुल्य मित्र हरिपक्षयोः, सर्वारंभी गुणातीतः, सर्वारंभी गुणातीतः, सर्वारंभी गुणातीतः, सर्वारंभः परित्यागी, सर्वारंभः परित्यागी गुणातीत सा उच्यते। मानापमानयोः तुल्य तुल्य मित्र पक्षारियोः, सर्वारंभ परित्यागी गुणातीत सा उच्यते, गुणातीत सा उच्यते। मां च यः अविचारेण भक्ति योगेन सेवते, मां च यः अविचारेण भक्ति योगेन सेवते, सः गुणान् समतीत्येतान्, सः गुणान् समतीत्येतान्, मामचे अविचारेण भक्ति योगेन सेवते, सा गुणान् समतीत्येतान् ब्रह्म भूयाय कल्पते। ब्रह्मणा हि प्रतिष्ठाम् अमृतस्य अव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्य एकांतिकस्य च। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे त्रैगुण्ययोगः नाम 14 श्री ओम श्री कृष्णम अर्पणम। ओम तत्सदिति, ओम तत्सदिति, ओम तत्सदिति।